ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्रूयते किम्? आम जी। अल्पाक्षरम् असन्दिग्धम् अल्पाक्षरम् असन्दिग्धम् सारवत् विश्वतोमुखम् सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। सूत्रं सूत्रविदो विदुः। युन् अयुन् ऋलक् ऋलक् ओङ् एओङ् ऐ औज् ऐऔज् वरट् हयवरट् लन् लन् ञमङणनं ञमङणनं जभै जभै ढढधश् घढधश् जबगडदश् जबगडदश् खफ छठथ छटतौ खफछठथचटतौ कपै कपै शशसर् शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि विसर्जनीयाः घण्टः अकुहविसर्जनीयां घण्टः यशानां तालु इचुयशानां तालु ऋटुरषाणां मूर्धा ऋतुरषाणां मूर्धा लुतुलसानां दन्ताः लिटुलसानां दन्ताः दन्ताः पूपू उपद्मानीयानाम् ओष्ठौ ऊपु उपध्मानीयानाम् ओष्ठौ ञमाङणनानां नासिका च ञामागणनानां नासिका च नासिका च एदैतो गो कण्ठथालु
ये दैतोः कण्ठतालु ओदौतो गोकण्ठ ओष्ठम् ओदौतोः कण्ठ ओष्ठम् अकारस्य दन्त ओष्ठम् वकारस्य दन्त ओष्ठम् जिह्वामूलीयस्य जिह्वामूल्यम् जिह्वामूलीयस्य जिह्वामूल्यम् नासिका अनुस्वारस्य नासिका अनुस्वारस्य रामो राजमनिः सदा विजयते रामं रमेशं भजे रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः नाभिहता निशाचरचमूः रामाय तस्मै नमः रामान्नास्ति पराय हेलो जी आम जी, we could hear you now जी। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे ओ राम मामुद्धर रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर संहितैकपदे नित्या संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु नित्या समासे वाक्ये तु सा विवक्षामपेक्षते सा विवक्षामपेक्षते किञ्चित् प्राब्लम् अस्ति अस्तु जी। अस्तु जी something happened. My screen is not moving. Can you hear me? आम जी, we could hear you जी। Just a minute. आम जी। अस्तु जी सः गायति सः गायति अस्मिन् उदाहरणे सन्धिं कृत्वा वदतु सः गायति किं रूपं भवति स गायति स गायति किम् अभवत् विसर्गस्य विसर्गस्य लोपः अभवत्। लोपः अभवत्। कथं जी तत्र अनु क्षम्यतां विसर्गः तत्र यकारः अदर्शनरूपेण अस्ति
यदि व्यञ्जने परे विसर्गस्य लोपः भवति। व्यञ्जने परे विसर्गस्य लोपः भवति, आदर्शनं भवति। व्यञ्जने परे कस्य विसर्गस्य कस्य विसर्गः अकारस्य पर यदि अकारान्त यदि विसर्गः अस्ति पूर्वम् अकारः अस्ति आं जी अनन्तरं व्यञ्जनम् अस्ति विसर्गस्य स्थाने किं भवति विसर्गस्य स्थाने यकारः अस्ति चेत् सै गायति किल्कम् आं जी यकारस्य लोपं कृत्वा सः गायति अन्यरूपं तु सै गायति इति अस्ति वा नास्ति जि। देन् कथं विकल्पेन यकारस्य लोपः भवति तत्र लोपः शाकल्यस्य न एषः सः एतयोः पृथक् सूत्रमस्ति अत्र किमपि न भवति यकारः न भवति यकारः भूत्वा तस्य लोपं भवति इति न एषः तथा सः एतत् शब्दस्य रूपाणि यत्र विसर्गः अस्ति अन्ते तद्वदेव तत् शब्दस्य रूपं यत्र विसर्गः अस्ति अन्ते तस्य लोपः भवति एकनिमिषम् पश्यतु अत्र 21 पश्यति वा नास्ति जी। नास्ति जि। 12-13 सूत्रमेव दृश्यते। 12-13 सूत्रमेव दृश्यते जी। 12-13 एव कथं किम् अभवत् एकनिमिषम् करोमि चेत् किम् इदानीं पश्यति वा न इदानीं पश्यति वा 13-14 हलो
पश्यतु 21 21 एषः सः Yes, जी. एषः विसर्गः in एषः or सः is dropped when followed by any letter except अकारः. एक्सेप्ट एतत् तदोः सुलोपो अथोः अनंत समासे अलि सूत्रेण एतत् तथा तत् शब्दस्य परस्य सु प्रत्ययस्य व्यञ्जने परे लोपः भवति तदेव अर्थः सः प्लस गच्छति अथवा एषः प्लस गच्छति एतत् तदोः इत्युक्ते एतत् शब्दस्य तथा तत् शब्दस्य सुलोप इत्युक्ते किम् सुलोपः प्रत्याहारस्य लोपः. सुप्रत्ययस्य तुम प्रत्ययस्य लोपः प्रत्ययस्य. सुप्रत्ययः अत्र पश्यतु सः अस्ति किल सः तौते अत्र सः कदा अभवत् कथम् अभवत् तद् शब्द प्लस सुप्रत्ययः सु इति सुप्रत्ययः प्रथमा विभक्ति एकवचन प्रत्यय किल सु आम् तदेव सु अत्र एतत् तदोः एतत् तत् शब्दः तत् शब्दस्य परस्य सुप्रत्ययस्य किं भवति लोपः भवति सुलोपः कदा पुल्लिङ्गे किं भवति सः इति पदं किल पुल्लिङ्गे ससु अत्र सु अस्ति सु इत्युक्ते सस् पदान्तसकारस्य स्थाने एव रु इति भवति अनन्तरं रेपः एव अवशिष्यते रेपस्य स्थाने एव विसर्गः भवति सः इति भवति एतावदेव सः पदस्य व्युत्पत्तिः भवति तत् शब्दात् अत्र विसर्गः अस्ति किल तत् विसर्गः तु सु इति प्रत्ययात् एव भवति तस्य लोपः भवति कदा भवति हलि परे व्यञ्जने परे सुलोपः अत्र अकोः अनुसमासे मास्तु एतत् किमिति एतत् न आवश्यकम् इदानीम् एतत् तदोः सुलोपः भवति कदा भवति व्यञ्जने परे अत्र सः इति अस्ति सः प्लस गच्छति अत्र विसर्गः अस्ति किल विसर्गः तु सु एव तस्य किं भवति लोपः भवति कदा व्यञ्जने परे सः गच्छति इति भवति तद्वदेव एतत् शब्दस्य अपि एतद् प्लस सु किं भवति पुल्लिङ्गे एषः भवति एषसु अनन्तरं सु इत्युक्ते पदान्त सकारः तस्मिन् स्थाने विसर्ग लु आदेशः अनन्तरं रेपः भवति अनन्तरं एषः भवति विसर्गः भवति एतावदेव एषः पदस्य व्युत्पत्तिः भवति अत्र एषः प्लस गच्छति इत्युक्ते अत्र विसर्गः अस्ति किल एषः अन्ते तत्तु सु एव प्रत्ययः एव सुप्रत्ययः एव तस्य लोपः भवति कदा भवति व्यञ्जने परे हलि परे आम् जी एषः प्लस गच्छति एष गच्छति इति रूपं भवति तदेव सूत्रस्य अर्थः एतत् तदोः सुलोपः एतत् तदोः इत्युक्ते एतत् तदोः का विभक्तिः षष्ठी विभक्तिः द्विवचनम् एतत् तदोः षष्ठी विभक्ति द्विवचनं तस्य तयोः किं भवति सुलोपः तु आदेशः प्रथमा विभक्ति एकवचनं तयोः सुलोपः भवति कदा भवति हलि परे एतत् तदोः
एतत् तदोः सुलोपः हलि परे लोपः भवति तदेव अर्थः अत्र पश्यतां लिखामि संस्कृते आं जी सुलोपः भवति तस्य एतत् तदोः एतद् तद् शब्दयोः एतत् तद् शब्दयोः किं भवति सु एतत् तद् शब्दयोः परयोः एतत् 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 तद् अथवा एतत् शब्दयोः परस्य सु प्रत्ययस्य सु इत्युक्ते प्रथमा विभक्ति एकवचनं सु सुप्रत्ययस्य किं भवति लोपः भवति सुलोपः भवति सुप्रत्ययस्य लिखामि सु प्रत्ययस्य लोपः भवति कदा भवति हलिपते एतत् शब्दयोः परस्य सुप्रत्ययस्य लोपः भवति हलिपरे एतदेव तस्य सूत्रस्य अर्थः 6.132 तत्कारणात् किं भवति पश्यतु तद् प्लस् सु कथं सः इति शब्दस्य व्युत्पत्तिः सुप्रत्ययं योजयित्वा कथं भवति इति अत्र लिखितं सु तत्र सः अस्ति किल सकारः विसर्गः तु सु एव तस्य लोपः भवति व्यञ्जने तद्वदेव एषः शब्दस्य इत्यपि एषः गच्छति सः गच्छति तद्वदेव इदानीं पश्यतु सः अन्य उदाहरणं सः खादति किं भवति अत्र स खादति खादति अत्रापि स खादति एव भवति सः खादति भवति न भवति अत्र विसर्गस्य स्थाने रुङ् अस्ति विसर्गस्य स्थाने खरिपरि किं भवति उपध्मानीयः विद्वामूल्ये भवति इति उक्तं किल पूर्वम् आं जी तत् न भवति अत्र विसर्गस्य लोपः एव भवति सः प्लस् खादति स खादति सः प्लस् पिबति स पिबति एव भवति पश्यतु एतत् ज्ञातव्यम् यत् अत्र 6.132 एतत् सूत्रम् एतत् तदोः सुलोपः सुलोपो अलि एतत् सूत्रम् अस्य सूत्रस्य अपवादः कुप्पौ कप्पौ च सूत्रस्य अपवादरूपेण वर्तते किम् उक्तवान् विसर्ग पश्यतु एकनिमिषं क्षम्यताम् different file I mistake open this file चिन्ता नास्ति it's okay doesn't matter but I'll show you just a some problem if I open doesn't open takes time system is पूर्वम् उक्तवान् किल 8337 कुप्पोः कप्पौ च इति सूत्रेण किं भवति विसर्गस्य यदि ककार खकार परे अथवा पकार पकार परे जख्वामूल्यः भवति उपत्माने भवति इति उक्तं किल आं जी तत् न भवति तद् एषः सः विसर्गस्य सु प्रत्ययस्य न भवति सु तु लोपः एव भवति सदा लोपः भवति यदि व्यञ्जने परे तस्य लोपः भवति कृपया ज्ञातव्यं प्लीज नोट जी your voice is not audible जी How is it audible? Hello? जी yes जी Yeah.
There is some noise, background, some class is going on. Sorry, ji. Arpita, there is some noise in your audio, Arpita. Background, some class or something, somebody is talking. Astu ji. Now, do you see the file? The Sanskrit file, what? Ji, aam ji. 23. This is our actual file. By mistake, I showed other file. Doesn't matter. I can copy paste that one. Astu ji. एतत् तत् शब्दयोः परस्य सुप्रत्ययस्य लोपः सुप्रत्यय इत्युक्ते सुबन्त प्रत्ययः तत् सुप्रत्यय प्रथमा विभक्ति एकवचन प्रत्ययः तस्य लोपः भवति कस्य केवलम् एतत् शब्दस्य तथा तत् शब्दस्य एतत् तथा तत् शब्दस्य परस्य सुप्रत्ययस्य लोपः भवति अतः सः प्लस खादति अत्र यद्यपि खर् वर्णः अस्ति तथापि विसर्गस्य किं न भवति ख अत्र जुक्वामूल्यः न भवति अर्धविसर्गः न भवति तस्य लोपः एव भवति विसर्गस्य एव लोपः भवति विसर्गस्य विसर्ग इत्युक्ते सु एव लोपः भवति सु न रुं भवति कृपया पश्यतु अत्र किम् अस्ति सः अस्ति किल सः इत्युक्ते सु एव तत्तु सु एव सु तस्य लोपः भवति रेपः न भवति अनन्तरं विसर्गः न भवति कार्ये अनन्तरम् अस्ति तत्कारणात् विसर्गः भवति इति किल पूर्वम् उक्तवान् किल तद् न भवति केवलं सु तस्य लोपः एव भवति स खादति इति तद्वदेव अत्रापि सः प्लस् खादति सः इत्युक्ते अत्र विसर्गः अस्ति कथं विसर्गः अस्ति पदस्य अन्ते विसर्गः अस्ति इदं किं कुर्मः सन्धिं कुर्मः सः पिबति विसर्गात् पूर्वं किम् अस्ति अत्र सु एव अस्ति सु अस्ति किल ससु प्लस् पिबति अत्र सु इति अस्य लोपः भवति कदा लोपः भवति हलिपरे व्यञ्जने परे स पिबति इति भवति एतावत् एव अत्रापि ससु गच्छति स गच्छति इति अवगच्छति आम जी केवलं सः पुल्लिंग प्रथमा विभक्ति एकवचन रूपं सः तथा एषः एतत् शब्दस्य प्रथमा विभक्ति पुल्लिंग प्रथमा विभक्ति एकवचन रूपं एषः तस्य विसर्ग न विसर्गः तत् सु एव प्रत्ययः सु प्रत्ययः एव तस्य लोपः भवति कदा लोपः भवति व्यञ्जने परे अस्तु जी एष सु गच्छति अन्ते किम् अस्ति पदस्य अन्ते सकारः अस्ति पदस्य अन्ते सुप्रत्ययः अस्ति सुप्रत्ययः तस्य लोपः भवति तदेव अस्य सूत्रस्य अर्थः एष गच्छति एतावत् ज्ञातव्यम् एष गच्छति इति तदेव एषः खादति एषः खादति इत्युक्ते एषसु खादति अनन्तरं सु लोपः भवति एष खादति कदापि सु स्थाने जिह्वामूल्यस्य आदेशः न भवति तस्य लोपः एव भवति नित्यम् एषः तद्वदेव एषः पिबति एषसु पिबति अनन्तरं सु लोपः भवति एष पिबति अवगच्छति आम जी केवलम् एषः सः पदस्य सु लोपः भवति तदेव अस्य सूत्रस्य अर्थः कुत्र अस्ति सपादसप्ताध्यायां प्रथमपादे 32+100 सूत्रम् अत्र अन्य उदाहरणमपि वदामि पश्यतु आम जी यदि अत्र अस्मिन् उदाहरणे गच्छति खादति इति व्यञ्जने परे अस्ति
यदि अत्र सः प्लस अहं स्वरवर्णः अस्ति चेत् किं भवति अत्र व्यञ्जने परे सु लोपः भवति इदानीम् अत्र आदेशः भवति सम्यक् अत्र एतत्तु सु एव प्रत्ययः तु सु एव अहं सु इत्युक्ते पदान्त सकारः अनन्तरं व्यञ्जनं नास्ति अत्र स्वरवर्णः अस्ति पदस्य अन्ते सकारः अस्ति पदान्तसकारः तस्मिन् स्थाने रु आदेशः भवति अनन्तरं किं भवति रु इत्युक्ते रेपः एव रेपः पूर्वं किम् अस्ति अकारः अस्ति परः अपि अकारः अस्ति तस्मिन् स्थाने कस्य आदेशः भवति सरहम् उकारस्य आदेशः भवति आदेशः आ प्लस उ किं भवति आ प्लस उ ओकारः ओकारः गुणादेशः भवति सो प्लस अहं सो इति अवग्रहम् अत्र सो इति येङ् अस्ति पदान्त येङ् अनन्तरं ह्रस्वकारः अस्ति पूर्वरूपसन्धिः भवति सो रूपं सोऽहं कृपया पश्यतु एतत्तु स्वर् परे किं भवति सोऽहम् इति रूपं केवलं व्यञ्जने परे सु लोपः भवति किन्तु स्वरे परे तस्य लोपः न भवति पूर्वं एतावत् कृतं तद्वदेव करणीयम् रोः स्थाने उकारः आदेशः कृत्वा अनन्तरं गुणादेशः कृत्वा अनन्तरं पूर्वरूपसन्धिं कृत्वा सोऽहमिति रूपं सिद्ध्यति सोऽहम् अवगच्छति आं जी एतत् तदोः सुलोपः एव अकोः अनन्तसमास इति अस्ति किन्तु तस्मिन् विषये इदानीं चर्चा न करणीया चिन्ता मास्तु केवलम् एतदेव ज्ञातव्यं सुलोपः भवति कदा भवति हलि परे कस्य शब्दस्य एतत् शब्दस्य तथा तत् शब्दस्य भवति इति ज्ञातव्यम् ओके आं जी अनन्तरं some problem is sir not able to move the file do you have exams daily yes ji even tomorrow ji tomorrow also